हरि बोला, हरि हरि बोला, हरि हरि बोला। तथा पदं तत्परिमागिताभ्यं यस्मिन् गतानां वर्तन्ते भूयः तमेव चाद्यं पुरुषं प्रपद्ये यथा प्रवृत्ते प्रसुता पुराणे निर्मालमोहादितसङ्गदोषा अध्यात्मविद्या चक्षुस्पर्शनं च रसनं घ्राणमेव च अधिष्ठात्मकः अहं वैश्वानरो मत्वा प्राणिनः उत्तम पुरुषस्तज्ञा परमात्मे दुधाहुतः जो लोकस्त्रयमाविश्य विवर्धः यस्मात्खरमते तोहो मक्षरानुयुत्तमः नमस्तोः कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय सच्चिदानन्दरूपाय विश्वसत्यानिहेतवे तापत्रयविनाशाय श्रीकृष्णाय वयम्।